दशकं 29 देवी पीठोत्पत्ति अतैकदा दृश्यत दक्षगेहे शाक्तं महस्तश्च बभूव बाला विज्ञायते शक्तिमिमां जगत्सु सर्वेऽपि हृष्टा अभवत् क्षणश्च दक्षस्वगेहापतितां चकार नाम्ना सतीं पोषयते स्म तां सः स्मरन् वचस्ते गिरिशाय काले प्रदायतां द्वौ समतोषयश्च एवं शिवशक्तियुतः पुनश्च बभूव गच्छत्सु दिनेषु दक्षः दैवात् शिवद्वेषमवापदेहं तत्पोषितं स्वं विजहौ सती च दुःखेन कोपेन च हासतीति मुहुर्वदन्नोद्धृतधारदेहः बभ्राम सर्वत्र हरः सुरेषु पश्यत्सु शाङ्की शिवमन्वचारीत् रुद्रां सविन्यस्त सती शरीरं विष्णुः शरौगैर्बहुशच्चकर्त एकैकशप्पेतुरमुष्य कण्डा भूमौ शिवे स 800 स्थलेषु यतो यतपेतुरिमे स्थलानि सर्वाणि तानि प्रतितानि लोके इमानि भूतानि भवानि देवी पीठानि सर्वागहरानि भान्ति त्वमेकमेवाद्वयमत्र भिन्ननामानि धृत्वा खलु मन्त्रतन्त्रैः सम्पूज्यमाना शरणागतानां भुक्तिं च मुक्तिं च ददासि मातः निर्विण्णचित्तः सती वियोगात् शिवस्मरंस्त्वां कुहचिन्निषन्नः समाधिमग्नो भवदेशलोकः शक्तिं विनाः विरसोलसच्च चिन्ताकुला मोहधियो विचीर्णतोषा महारोगनिपीडिताश्च सौभाग्यहीना विगताभिलाषाः सर्वे सतोद्विग्नहृदो बभूवुः शिवोऽपि शक्त्या सहितः करोति सर्वं वियुक्तश्च तया जडः स्यात् मास्तु मे शक्तिवियोग एष दासोऽस्मि भूयो वरदे नमस्ते। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतः स्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते।